ஸ்ரீமத் பாகவதம் 7வது ஸ்கந்தம் 2வது அத்தியாயம். அத द्वितीयोऽध्यायः. नारद उवाच भ्रातर्येवं विनिहते हरिणा क्रोधमूर्तिना हिरण्यकशिपुराजन् पर्यताप्यदृशा शुचा आगच्छेदं वृषा घूर्न सन्दष्टदशनच्छदः कोपोज्ज्वलद्भ्यां चक्षुर्भ्यां निरीक्ष्य धूम्रम् अम्बरम् करालदं श्रोघ्रदृष्ट्या दुष्प्रेक्ष्य भ्रुकुटीमुखः शूलमुद्यम्य सदसि दानवानिदम् अब्रवीत् भो भो दानवदैतेयाद्विमूर्धं स्रक्षशम्बर शतबाहो हयग्रीव नमुचे पाक इल्वल विप्रचित्ते मम वचः पुलोमन् शकुनादयः शृणुतानन्तरं सर्वे क्रियतामाशु माचिरम् सपत्नैर्घातितशूत्रैर्भ्राता मेधयितः सुहृत् पार्ष्णिग्राहेण हरिणा समेनाप्युपधावनैः तस्य त्यक्तस्वभावस्य गृणेर्मायावनौकसः भजन्तं भजमानस्य बालस्यैवास्तिरात्मनः मच्छूलभिन्नग्रीवस्य भूरिना रुधिरेण वै रुधिरप्रियं तर्पयिष्ये भ्रातरं मे गतव्यतः तस्मिन् कूटे हिते नष्टे कृत्तमूले वनस्पतौ विटपा इव शुष्यन्ति विष्णुप्राणाद्दिवौकसः तावद्याथ भुवं यूयं विप्रक्षत्रसमेधितां सुदयध्वं तपोयज्ञस्वाध्यायव्रतदानिनः विष्णुद्विजक्रियामूलो यज्ञो धर्ममयपुमान् देवर्षिपितृभूतानां धर्मस्य च परायणम् यत्र यत्र द्विजागावो वेदावर्णाश्रमक्रियाः तं तं जनपदं यात सन्दीपयत वृष्यत इति ते भर्तृनिर्देशम् आदाय शिरसा आधृताः तथा प्रजानां कदनं विददु कदनप्रियाः पुरग्रामव्रजोद्यानक्षेत्रारामाश्रमाकरान् खेटखर्वटघोषांश ददुः पत्तनानि च केचित् खनित्रे बिभुतुः सेतुप्रकारा गोपुरान् आजीव्यां शिशिदुर्वृक्षान् केचित् परशुपाणयः प्रादहन् शरणान्यन्ये प्रजानां ज्वलितोन्मुखैः एवं विप्रकृते लोके दैत्येन्द्रानुचरैर्मुहुः दिवं देवा परित्यज्य भुवि चेरुरलक्षिताः हिरण्यकशिपुर्भ्रातुः सम्परेतस्य दुःखितः कृत्वा खडोत्कादिनी भ्रातृपुत्रान् सान्त्वयत् शकुनिं शम्भरं दृष्टं भूतसन्तापनं वृकं कालनाभं महानाभं हरिश्मश्रुमथोत्कचम् तन्मातरं वृषभानुं दितिं च जननीं गिरा श्लक्ष्णया देशकालज्ञ इदमाह जनेश्वर हिरण्यकशिपुरुवाच अम्बाम्बहे वधूपुत्रा वीरमार्हत शोचितुं रिपोरभिमुखे श्लाघ्य शूराणां वद ईप्सितः भूतानामिह संवास प्रभायामिव संवृते दैवेनैकत्र नितानम् उन्नितानं स्वकर्मभिः नित्य आत्मा व्ययशुद्ध सर्वगः सर्ववित्परः धत्ते सावात्मनो लिङ्गं मायया विसृजन् गुणान् याताम्बस प्रचलता तरवोऽपि चला इव चक्षुषा भ्राम्यमानेन दृश्यते चलतीव भूः
एवं गुणैर्भ्राम्यमाणे मनस्य विकलपुमान् याति तत्साम्यतां भद्रे ह्यलिङ्गो लिङ्गवाग्निव एष आत्मविपर्यासो ह्यलिङ्गे लिङ्गभावना एष प्रिया प्रियैर्योगो वियोगो कर्म संस्मृतिः सम्भवश्च विनाशश्च शोकश्च विविधस्मृतः अविवेकश्च चिन्ता च विवेका स्मृतिरेव च अत्राप्युदाहरन्तीमम् इतिहासं पुरातनं यमस्य प्रेतबन्धूनां संवादं तं निबोधतः ऊषी नरेष्वबुद्राजा सुयज्ञ इति विश्रुतः सपत्नै निहतो युद्धे ज्ञातयस्तम् उपासत विशीर्णरत्नकवचं विभ्रष्टाभरणसृजम् शरनिर्भिन्नहृदयं शयानमसृगाविलम् प्रकीर्णकेशं ध्वस्ताक्षं रभसा दष्टदच्छदम् रजकुण्डमुखाम्भोजं छिन्नायुधभुजं मृधे उषी नरेन्द्रं विधिना तथा कृतं पतिमहिष प्रशमीक्ष्य दुःखिताः हतास्मनातेति करैरुरोभृशं घ्नन्त्योमुहुस्तद्भतयोरुपापतन् रुदत्यवुच्चै दयिताङ्घ्रिपङ्कजं सिञ्चन्त्य अश्वै कुचकुङ्कुमारुणैः विस्रस्तकेशाभरणाशुचं नृणां सृजन्त्य आक्रन्दनया विलेपिरे अहो विधात्रा करुणेन न प्रभो भवान् प्रणीतो दृघगोचरां दशाम् उषी नरानमसि वृद्धितपुरा कृतोऽधुना येन शोचां विवर्धनः त्वया क्रुद्धं वयं महीपते कथं विना स्याम सुहृत्तमेन ते तत्रानुयानां तव वीरपादयोः शुश्रूषतीनां दिशयत्र यास्यसि एवं विलपतीनां वै परिगृह्य मृतं पतिम् अनिच्छतीनां निर्हारमार्गोस्तं समन्यवर्तत तत्र प्रेतबन्धूनाम् आश्रुत्य परिदेवितम् आहतान् बालको भूत्वा यमस्वयमुपागतः यम उवाच अहो अमीषां वयसाधिकानां विपश्यतां लोकविधिं विमोहः यत्र गतस्तत्र गतं मनुष्यं स्वयं सधर्मा अपि शोचन्त्यपार्थम् अहो वयं धन्यतमा यदत्र त्यक्ता पितृभ्यां न विचिन्तयामः अभक्ष्यमाणा अबला मृगादिभिः स रक्षिता रक्षति यो हि गर्भे य इच्छयेष सृजतीतमव्ययो य एव रक्षति अवलुम्पते च यः तस्याबलाक्रीटनम् आहुरीषितुश्चराचरं निग्रहसङ्ग्रहे प्रभुः पतिच्युतं तिष्ठति दिष्टरक्षितं गृहे स्थितं तद्विगतं विनश्यति जीवत्यनाथोऽपि ततीक्षितो वने गृहेऽपि गुप्तोऽस्य हतो न जीवति भूतानि दैस्तर्निजयोनिकर्मभिर्भवन्ति कालेन भवन्ति सर्वशः न तत्र आत्मा प्रकृतावपि स्थितस्तस्या गुणैरन्यतमो निबध्यते इदं शरीरं पुरुषस्य मोहजं यथा पृथक् भौतिकमीयते गृहम् यथोदके पार्थिवतैजसर्जनः कालेन जातो विकृतो विनश्यति यथा नलो धारुषि भिन्नयीयते यथा नीलो देहगतः पृथक् स्थितः यथा नभः सर्वगतं न सज्जते तथा पुमान् सर्वगुणाश्रयः परः सुयज्ञोऽन्वयं शेते मूढाय मनुशोचत यश्रोतायोऽनुवक्ते स न दृश्यते कर्हिचित् न श्रोतानानुवक्तायं मुख्योऽप्यत्र महानशुः
यस्त्विहेन्द्रियवनात्मा स चान्यप्राणदेहयोः भूतेन्द्रियमनोलिङ्गान् देहानुच्चावचान् विभुः भजन्त्युत्सृजति हि अन्यस्तच्चाभिस्वेन तेजसा यावल्लिङ्गान्वितो हि आत्मा तावत् कर्मनिबन्धनम् तपो विपर्ययक्लेशो मायायोगानुवर्तते वितथाभिनिवेशोऽयं यद्गुणेष्वर्थदृग्वचः यथा मनोरथस्वप्न सर्वमैन्द्रियकं वृषा अत नित्यमनित्यं वा नेह शोचन्ति तद्विदः नान्यथा शक्यते कर्तुं स्वभावशोचतामिति लुब्धगो विपिने कश्चिन् पक्षिणां निर्मितो अन्तकः विदत्य जालं विददे तत्र तत्र प्रलोभयन् कुलिङ्गमिथुनं तत्र विचरत् समदृश्यत तयो कुलुङ्गी सहसा लुब्धकेन प्रलोभिता सा सज्जत शिशस्तन्त्यां महिषी कालयन्त्रिता कुलिङ्गस्तां तथा आपन्नां निरीक्ष्य भृशदुःखितः स्नेहादकल्पकृपणां पर्यदेवयत् अहो आकरुणो देव स्त्रिया आकरुणया विभुः कृपणं मानुषोचन्त्या दीनया किं करिष्यति कामं नयतु मां देव किमध्येनात्मनो हि मे दीनेन जीवता दुःखम् अनेन विदुरायुषा कथं व्रजात पक्षांस्तान् मातृहीनान् बिभर्म्यहम् मन्दभाग्या प्रतीक्षन्ते नीडे मे मातरं प्रजाः एवं कुलिङ्गं विलपन्तमारात् प्रिया वियोगोतुरम् अश्रुकन्तम् स एव तं शाकुनिकशरेण विव्याधकालप्रहितो विलीनः एवं यूयमपश्यन्त्य आत्मापायमद्बुधयः नैनं प्राप्स्यत शोचन्त्य पतिं वर्षशतैरपि हिरण्यकशिपुरुवाच बाल एवं प्रवदति सर्वे विस्मितचेतसः ज्ञातयो मे निरे सर्वम् अनित्यमयतोत्थितम् यमयेतदुपाख्याय तत्रैवान्तरधीयत ज्ञातायोऽपि सुयज्ञस्य चक्रुर्यत्साम्बरायिकम् ततः शोचतमायूयं परं चात्मानमेव च क आत्मा क परो वात्र स्वीयपारक्य एव वा स्वपराभिनिवेशेन विनज्ञानेन देहिनाम् नारद उवाच इति दैत्यपतेर्वाक्यं दितिराकर्ण्य सस्नुषा पुत्रशोकं क्षणात् त्यक्त्वा तत्त्वे चित्तमाधारयत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे दितिशोकापनयनं नाम द्वितीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। सद्गुरुनाथ महाराज की जय।